नमस्कार मित्राणि शुभसन्ध्या। अद्य संस्कृतभाषामनोविज्ञानं पुनश्च शिक्षणपद्धतीनां सम्पर्के भाषाकौशलानां सम्पर्के एकस्मिन् नूतनसत्रे वयं सर्वे उपस्थिताः। पूर्वं वयं नवभागेषु भिन्नभिन्नप्रश्नान् अपि आलोचितवन्तः। अग्रे अपि CHT परीक्षा यद्यपि OSSC अधीने अस्ति, अतः तदनुगुणं कीदृशाः प्रश्नाः भविष्यन्ति तदर्थमपि सिद्धतां चलति। अग्रे तादृशाः प्रश्नाः अपि भविष्यन्ति एव। आरम्भं कुर्मः एव। दशमभागं ये नूतनाः सन्ति ते तु नाम सब्स्क्रैब् इत्यादिकं कर्तुम् अर्हन्ति, किन्तु नियुक्तिसम्पर्के सूचनां प्राप्तुं भवन्तः इन्स्टाग्राम् मध्ये फलो कर्तुम् अर्हन्ति। PDF आदिकं प्राप्तुं टेलिग्राम् मध्ये प्रवेष्टुं शक्नुवन्ति एव। प्रारम्भं कुर्मः। प्रथमः प्रश्नः अस्ति, अभिनयः विधि अभिनयः कति विधः भवति? कति विधयः भवति? स्थाने विधे इति अभवत्। अभिनयः कति विधे भवति? द्विविधः, चतुर्विधः, त्रिविधः, पञ्चविधः। समीचीनम् उत्तरं ये जानन्ति वक्तुं शक्नुवन्ति एव। अभिनयः मुख्यतः कतिविधं भवति? द्विविधः अथवा चतुर्विधः, त्रिविधः, पञ्चविधः। सम्यक् उत्तरम् अत्र भवति। अभिनयः अस्माकं चतुर्भागेषु विभक्तः भवति एव, चतुर्विधः भवति। यथा ते च वर्तन्ते आङ्गिक, वाचिक, सात्विक, आरह्य। एवं प्रकारेण चतुर्षु भागेषु अस्माकम् अभिनयविधिः विभक्तः भवति। एकवारं पुनश्च वदामि। एकं प्रारम्भिकसमये भवति आङ्गिक, अत्र लिखामि यदि सम्भवति चेत् अपि भवन्तः अपि लिखन्तु आङ्गिक। परवर्ती समये तद्वदेव भवति वाचिक, वाचिक इति भवति। पुनश्च अस्ति सात्विक, सात्विक, पुनश्च अस्ति आर्ह्य, आर्ह्य। अत्र लेखनाय तथा स्थानमपि न भवति। अतः एवं प्रकारेण अभिनयविधिः चतुर्षु भागेषु विभक्तः भवति। परवर्ती प्रश्नः अस्ति, दृश्यश्रव्यसाधनेषु प्रमुखसाधनम् अस्ति। दृश्य पुनश्च श्रव्य एतद् अस्माकम् उपकरणम् अस्ति। दृश्यश्रव्य उपकरणेषु प्रमुखसाधनं किम् अस्ति? आकाशवाणी, पुस्तकं, दूरदर्शनं, श्यामफलकं। पश्यामः चेत् अत्र समीचीनो विकल्पः भवति एव। अस्माकम् उपकरणानि त्रिषु भागेषु विभक्तः भवति। एकं भवति दृश्य उपकरणं, द्वितीयं भवति श्रव्य उपकरणं, तृतीयं भवति दृश्यश्रव्य उपकरणम्। अतः दृश्यश्रव्य उपकरणेषु प्रमुखं साधनं किम् अस्ति इति प्रश्नं करोति एव। पश्यतु अत्र समीचीनः विकल्पः भवति एव दूरदर्शनम् इति। यतोहि आकाशवाणी किम् अस्ति? आकाशवाणीद्वारा वयं केवलं श्रोतुं शक्नुमः, अतः एतत् श्रव्य उपकरणम् अस्ति। पुस्तकं दृश्योपकरणम् अस्ति, यतः अयं विकल्पः अपि अशुद्धं। श्यामपट्टः अपि किं भवति? केवलं दृश्योपकरणं, किन्तु दृश्यश्रव्य इत्युक्ते दूरदर्शनम् एव भवति। अतः सम्यक् विकल्पः अत्र दूरदर्शनम् इति एव भवति। परवर्ती प्रश्नं, तृतीयं प्रश्नं पश्यन्तु। पुनश्च उपकरणसम्पर्कीय एव अस्ति प्रश्नः। दृश्यसाधनानां सर्वोत्तमसाधनं किम् अस्ति? यद्वयं दृश्यसाधनेषु सर्व उत्तमं साधनं किम् अस्ति? श्यामफलकं, पुस्तकं, चलचित्रं, नाटकं। नाटकं पश्यन्तु अत्र किम् अस्ति? नाटकं पुनश्च चलचित्रम्, एतद्द्वयम् अस्ति दृश्यश्रव्य उपकरणम्, एतत् स्मरणे स्थापयन्तु। किन्तु पुस्तकम् अस्ति दृश्योपकरणं, श्यामफलकम् भवति दृश्योपकरणम्। अतः प्रश्नः दृश्योपकरणसम्पर्के अस्ति, अतः समुचितविकल्पः अत्र किं भवति? दृश्योपकरणेषु सर्वोत्तमसाधनम् अस्ति श्यामफलकम् इति। अतः समुचितविकल्पः श्यामफलकम् इति भवति। उपकरणसम्पर्के अपि प्रश्नः एकं द्वयं तु समागच्छति एव। CTET निमित्तमपि आगच्छति, तत्र CHT मध्ये अपि प्रश्नः आगच्छति। अतः सर्वेषु विषयेषु अपि अस्माकं किञ्चित् ध्यानं दातव्यमेव। परवर्ती प्रश्नं पश्यामः। पाठ्यपुस्तकस्य उद्देश्यानि सन्ति। पाठ्यपुस्तकानाम् उद्देश्यं किम् अस्ति? वयं पाठ्यपुस्तकानि स्थापयामः, पाठ्यपुस्तकानां निर्माणं भवति, तस्य उद्देश्यं, मुख्य उद्देश्यं किम् अस्ति? बालकानां ज्ञानस्य सीमायाः विस्तारः। बालकानां यावत् ज्ञानम् अस्ति तस्य ज्ञानस्य सीमायाः विस्तारं सः लक्ष्यम् अस्ति वा? तद् लक्ष्यम् अस्ति। अथवा व्यावहारिकज्ञानस्य सम्पादनाय प्रेरणा, अत्र प्रेरणा इति अभवत् प्रेरणास्थाने। व्यावहारिकज्ञानस्य सम्पादनाय प्रेरणा, यद् व्यवहार आवश्यकमस्ति ज्ञानं तस्य तद् प्रदानाय प्रेरणा प्रदानं। यथा व्यावहारिक इत्युक्ते वयं यत् अध्ययनं कुर्मः तद् वयं व्यवहारं कर्तुं न शक्नुमः, केवलं तत् पुस्तके एव सीमितं भवति। अतः व्यावहारिकज्ञानस्य सम्पादनाय प्रेरणाप्रदानम्। अथवा छात्राणां कल्पनाशक्तेः विकासः, छात्राः किं चिन्तयन्ति तस्य कल्पनाशक्तेः विस्तारनिमित्तम् आवश्यकं, विकासनिमित्तम् आवश्यकम्, अथवा उपयुक्तानि त्रीणि अपि। पश्यामः चेत् तत्र समुचितविकल्पः भवति चतुर्थविकल्पः। पाठ्यपुस्तकानाम् अस्माकं लक्ष्यं किम् अस्ति? उद्देश्यं किं भवति? बालकानां ज्ञानस्य वर्धनं भवति, एतत् अस्माकं लक्ष्यं भवति एव। व्यावहारिकज्ञानं प्राप्नुवन्तु, एतदपि लक्ष्यं भवति। कल्पनाशक्तेः विकासः भवति, एतदपि लक्ष्यं भवति। अतः समुचितविकल्पः अत्र भवति उपयुक्तानि त्रीणि, उपयुक्तानि सर्वाणि अपि किं भवति? पाठ्यपुस्तकस्य उद्देश्यं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः।
संस्कृतशिक्षण मूल्याङ्कनस्य साधनभूताः भवन्ति। संस्कृतशिक्षणस्य अथवा मूल्याङ्कनार्थम् एतेषु कः साधनभूतः वा अथवा साधनभूत अस्ति? बुद्धिपरीक्षा, पुनश्च अभिरुचिपरीक्षा, आसक्तिपरीक्षा अथवा उपयुक्तः सर्वे। एकवारम् एकं विषयम् अत्र अवगच्छन्तु। यदि एवं चतुर्थविकल्प आगच्छति उपयुक्तः सर्वे इति, तर्हि चतुर्थविकल्प अधिकाधिकस्थाने एव शुद्धं भवति। अतः तत् स्मरणे स्थापयन्ति एव। संस्कृतशिक्षणस्य मूल्याङ्कनस्य साधनभूता भवन्ति। पश्यन्तु, मूल्याङ्कनं किमर्थं वयं कुर्मः? छात्राणाम् अस्माकं लक्ष्यं भवति मूल्याङ्कनस्य बुद्धिपरीक्षा, छात्राणां कियत् ज्ञानमस्ति तद् ज्ञातुं वयं परीक्षां कुर्मः। अभिरुचिपरीक्षा, छात्राणां कस्मिन् क्षेत्रे रुचिः अस्ति तद् ज्ञातुं वयं परीक्षां कुर्मः, अतः अयं विकल्पः शुद्धम् अस्ति। आसक्तिपरीक्षा, छात्राणाम् आसक्ति कस्मिन् क्षेत्रे अस्ति, छात्रः किं भवितुम् इच्छति, तस्य कुत्र आसक्तिः अस्ति, कुत्र अनुरक्तिः अस्ति इत्यादि ज्ञातुमपि आवश्यकं भवति। अतः सम्यक् विकल्पत्र किं भवति? उपयुक्ताः सर्वः इति। अयं सर्वे एव भवन्ति संस्कृतशिक्षणस्य मूल्याङ्कनस्य साधनभूताः एव। अतः समुचितविकल्पत्र किं भवति? चतुर्थविकल्पः एव। परवर्ती प्रश्नं पश्यन्तु। लघुकाष्ठखण्डस्य व्यवहारः कुत्र क्रियते? लघुकाष्ठखण्डं वयं कुत्र व्यवहारं कुर्मः? वस्तुनिष्ठपरीक्षायाम् अथवा शलाकापरीक्षायां, निबन्धपरीक्षायाम्, अन्ताक्षरीपरीक्षायाम्, परीक्षणाय। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति लघुकाष्ठखण्डस्य व्यवहारः कुत्र अधिकाधिकः भवति इत्युक्ते शलाकापरीक्षायां। शलाकापरीक्षा तु विषये भवन्तः जानन्ति एव। शलाकापरीक्षा किं भवति? संस्कृतसाहित्यक्षेत्रे, संस्कृतशास्त्रक्षेत्रे एव परिदृश्यते। शलाकापरीक्षा मध्ये किं भवति? प्रारम्भिकसमये यः अध्यापकः भवति, अध्यापकाः भवन्ति, पुस्तकस्य मध्ये एकं शलाकं स्थापयन्ति, अनन्तरं पुस्तकस्य उन्मोचनं कुर्वन्ति, एकं परिच्छेदम् अथवा वाक्यं वदन्ति, तदनन्तरं ते सः छात्रः सम्पूर्णमेव अग्रे वदिष्यति। सा परीक्षा भवति शलाकापरीक्षा। केवलं संस्कृतमूल्याङ्कने एव इयं परीक्षा एव प्रचलति, अन्यक्षेत्रे तथा न प्रचलति। अत्र प्रश्नः अस्ति लघुकाष्ठखण्डस्य व्यवहारः कुत्र क्रियते? अत्र समीचीन उत्तरं भवति शलाकापरीक्षा। यतोहि वस्तुनिष्ठपरीक्षायां सर्वे प्रश्नाः वैकल्पिकयुक्ताः भवन्ति, अतः अयं विकल्पः शुद्धं। निबन्धपरीक्षायामपि न भवति, यतोहि यत्र लेखनकार्यं चलति। अन्त्याक्षरी इत्युक्ते अन्तिमाक्षरं नीत्वा वक्तव्यम्, अतः अयं विकल्पः शुद्धं भवति। शुद्धं विकल्पः भवति क्षम्यतां शलाकापरीक्षा इति। लघुकाष्ठखण्डस्य व्यवहारः कुत्र भवति इत्युक्ते शलाकापरीक्षायां भवति। परवर्ती प्रश्नः अस्ति उपचारात्मकशिक्षणं कर्तुं शक्यते। उपचारात्मकशिक्षणम् इत्युक्ते किम् इति प्रश्नं करोति। मूल्याङ्कनं पाठ्यपुस्तकेन भवति, गुरुमुखेन भवति, न किमपि। उपचारम् इत्युक्ते ट्रीट्मेण्ट् इति वक्तुं शक्नुमः एव। आङ्ग्लभाषायां तस्य अर्थं भवति ट्रीट्मेण्ट् इति। यतोहि उपचारमेव बहु सरलम् अस्ति। उपचारात्मकशिक्षणं किमर्थं कर्तुं वयं शक्नुमः? अतः उपचारात्मकशिक्षणेन अस्माकं कः लाभः इति प्रश्नं करोति एव। अत्र पश्यामः चेत् उपचारात्मकशिक्षणं वयं मूल्याङ्कनेन कर्तुं शक्नुमः एव। उपचारात्मकशिक्षणं वयं मूल्याङ्कनद्वारा कर्तुं शक्नुमः एव। अत्र सम्यक् विकल्पः अस्ति मूल्याङ्कनम् इति। मूल्याङ्कनद्वारा वयम् उपचारात्मकशिक्षणं कर्तुं शक्नुमः एव। परवर्ती प्रश्नं प्रति गच्छामः। वस्तुनिष्ठपरीक्षायाः प्रकाराः भवन्ति। वस्तुनिष्ठपरीक्षायाः प्रकार इत्युक्ते विभाजनं कुत्र भवति? बहु समाधानप्रश्नः, रिक्तस्थानपूरणं, सत्यासत्यनिर्णयः, उपयुक्ताः सर्वे इति। वस्तुनिष्ठपरीक्षायाः प्रकाराः भवन्ति। कीदृशाः प्रश्नाः भवन्ति? बहु समाधानप्रश्नः अथवा रिक्तस्थानपूरणम् अथवा सत्यासत्यनिर्णयः, उपयुक्त सर्वे। वस्तुनिष्ठ इत्युक्ते यद् मल्टिपुल् चाय्स् आगच्छति किल, तस्मिन् सन्दर्भे प्रश्नः अस्ति। कीदृशाः प्रश्नाः तत्र भवन्ति इत्युक्ते तत्र बहु समाधान इत्युक्ते 4 विकल्पाः सन्ति, तेषामपि उत्तराणि लेखनाय अपि तत्र नियमः भवति। रिक्तस्थानपूरणाय अपि नाम विकल्पः भवति। सत्यासत्य टिक्बुल् अपि शुद्धम् अथवा अशुद्धम् एतत् स्थापनाय अपि विकल्पः भवति। अतः सम्यक् विकल्पः अत्र उपयुक्ताः सर्वे इति। वस्तुनिष्ठपरीक्षायाः अंशाः इमे सर्वे सन्ति एव। परवर्ती प्रश्नं पश्यामः। छात्रस्य ज्ञानात्मकक्षेत्रस्य परीक्षणां कर्तुं शक्यते। छात्रस्य ज्ञानं कियत् अस्ति तद् ज्ञातुं वयं कीदृशी परीक्षां कर्तुं शक्नुमः अथवा किं कर्तुं शक्नुमः? अत्र शून्यस्थानम् अस्ति। छात्रस्य ज्ञानात्मकक्षेत्रस्य परीक्षणं वयं केन कर्तुं शक्नुमः? अध्ययनेन, परीक्षया, पाठ्यपुस्तकेन, भाषणेन। पश्यामः चेत् अत्र समीचीनविकल्पः भवति किमेव, अत्र छात्राणां वयं ज्ञानात्मकक्षेत्रस्य परीक्षणं कर्तुं परीक्षया कर्तुं शक्नुमः। छात्रस्य कियत् ज्ञानम् अस्ति तद् ज्ञातुं वयं किं कुर्मः? परीक्षा एव कुर्मः। वयं विषयं पाठितवन्तः, इदानीं वयं यावत् पाठितवन्तः तत् सर्वं छात्रेण अधीतम् अथवा तस्य बोधनम् अभवत् अथवा न अभवत्, एतत् सर्वं वयं केन ज्ञातुं शक्नुमः इत्युक्ते परीक्षया। परीक्षाद्वारा एव एतत् वयं ज्ञातुं शक्नुमः एव
किं छात्रस्य ज्ञानात्मकक्षेत्रस्य परीक्षणमपि कर्तुं शक्नुमः एव। अतः सम्यक् विकल्पः अत्र परीक्षया इति भवति। परवर्ती प्रश्नः अस्ति, पश्यन्तु। संस्कृतभाषा शिक्षणानां विकासः भवति। संस्कृतभाषाशिक्षणानां विकासः केन भवति? कौशलैः, नाटकैः, पठनैः, दर्शनैः। अद्यतन प्रश्नाः ये सन्ति अत्यन्तसरलाः प्रश्नाः सन्ति एव। प्रायः एतादृशः प्रश्नः यदि परीक्षायाम् आगच्छन्ति चेत् बहु उत्तमं, बहु लाभाय भवति। संस्कृतभाषाशिक्षणानां विकासः भवति कौशलैः, नाटकैः, पठनैः, दर्शनैः। पश्यामः चेत् अत्र समुचितविकल्पः किं भवति? भाषाविकासाय कौशलानाम् आवश्यकं भवति। अतः समुचितविकल्पः किं भवति? कौशलैः। कानि कौशलानि इत्युक्ते तत्र भवति श्रवणं, भाषणं, पठनं, लेखनम्। एतानि चत्वारि कौशलानि सन्ति। एतैः चतुर्ैः कौशलैः वयं किं कर्तुं शक्नुमः? नाम छात्राणां भाषाशिक्षणस्य विकासं कर्तुं शक्नुमः। अतः सम्यक् विकल्पः किम् अस्ति? कौशलैः इति भवति एव। कौशलद्वारा एव छात्राणां कृते भाषाशिक्षणं प्रचलति। परवर्ती प्रश्नं पश्यन्तु। बालकेषु कल्पनाशक्तेः विकासः भवति। बालकानां कल्पना चिन्तनशक्तेः विकासः कुत्र भवति? कक्षानायकविधिद्वारा, कथाकथनविधिद्वारा, भाषणविधिद्वारा, वादविवादविधिद्वारा। सम्यक् विकल्पः किं भवितुमर्हति? भवन्तः वक्तुं शक्नुवन्ति एव। बालकानां कल्पनाशक्तेः विकासः कुत्र भवति? तत्र पश्यामः चेत् तत्र समीचीनविकल्पः किं भवति? कथाकथन इति। बहवः वदन्ति अन्य भाषणविधिः इति, किन्तु सम्यक् विकल्पः अत्र कथाकथनं भवति। कथामध्ये किं भवति? सः यदा कथां वदति तस्मिन् समये सः चिन्तनं करोति, एकां नूतनं कथां चिन्तयति। प्रायतः बालानां कृते एव कथाकथनविधिः अस्ति, न तु सर्वेषां कृते। अतः कथाकथनविधिद्वारा एव किं भवति? बालकानां कल्पनाशक्तेः विकासः भवति। एकम् उदाहरणं वदामि। एकां कथां सः चिन्तयति। तत्र भवति कच्छपशशक कथाविषये सः चिन्तितवान् एव। इदानीं सः तां कथां दृष्ट्वा सः इतोपि नूतनाः कथाः चिन्तयति एव। अतः कथाकथनद्वारा किं भवति? कल्पनाशक्तेः विकासः भवति, अत्र संशयः नास्ति। कक्षानायकविधिद्वारा किं भवति? लीडर्शिप् क्वालिटि सः प्राप्नोति। सः लीडर्शिप् कथं भवेत्, कथं नायकत्व इत्यादि विषये सः कथाकथनविधिद्वारा प्राप्नोति। भाषणविधिद्वारा तस्य भाषणकौशलस्य विकासं भवति। वादविवादद्वारा तस्य तार्किकशक्तेः विकासः भवति, किन्तु कल्पनाशक्तेः विकासार्थं कथाकथनविधिः एव सर्वोत्तमं भवति एव। परवर्ती प्रश्नं पश्यन्तु। द्वादश प्रश्नः अस्ति। संस्कृतभाषाशिक्षणे अनुवादविधिः कः उच्यते? ट्रान्स्लेशन् मेथड्। संस्कृतभाषाशिक्षणे ट्रान्स्लेशन् मेथड् इत्युक्ते किम् इति प्रश्नं करोति एव। ट्रान्स्लेशन् मेथड् इत्युक्ते किम् इति अत्र प्रश्नं करोति। सूत्रविधिः, व्याकरणविधिः, भण्डारकरविधिः, पारायणविधिः। अनुवाद इत्युक्ते विधिः इत्युक्ते किं विधिः अथवा का विधिः इति प्रश्नं करोति। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति भण्डारकरविधिः। सम्यक् विकल्पः अत्र किं भवति? भण्डारकरविधिः इति। भण्डारकरविधिः एव किम् उच्यते? अनुवादविधिः इति उच्यते एव। सूत्राणां यत्र पाठनं भवति तदुच्यते सूत्रविधिः। व्याकरणस्य यत्र पाठनं भवति व्याकरणविधिः इति यत्र व्याकरणस्य नाम शिक्षादानं चलति। केषुचित् स्थानेषु व्याकरण अनुवादपद्धतिः अपि वदन्ति, किन्तु अत्र सम्यक् विकल्पः भण्डारकरविधिः भवति। यतोहि अनुवादपद्धत्याः अपरनाम अस्ति भण्डारकरपद्धतिः इति। पारायणविधिः अत्र पारायणं चलति। यथा रामचरितमानसस्य पारायणं भवति, सिद्धान्तकौमुद्याः पारायणं चलति, अष्टाध्यायी पाणिनि अष्टाध्यायी व्याकरणस्य यत्र पारायणं चलति तत्सर्वं भवति पारायणविधिः। अतः सम्यक् विकल्पः अत्र किं भवति? भण्डारकरविधिः इति। परवर्ती प्रश्नं पश्यामः। कुशाग्र सामान्य पुनश्च मंदबुद्धि छात्राणां कृते कः सिद्धान्तः समुपयुक्तः? अत्र वैयक्तिकभिन्नतायाः सिद्धान्तः, अनुपातक्रमयोश्च सिद्धान्तः, समवायसिद्धान्तः, मौखिककार्यस्य सिद्धान्तः। प्रश्नम् अवगच्छन्तु। कुशाग्र इत्युक्ते अत्यन्तबुद्धिमान्, सामान्य इत्युक्ते मध्यमवर्गीयाः, मंदबुद्धि इत्युक्ते ये दुर्बलाः। एतादृशाणां छात्राणां कृते कः सिद्धान्तः समुपयुक्तः? भाषाशिक्षणस्य केचन सिद्धान्ताः सन्ति, तान् तु वयं सीटेट् समये चर्चितवन्तः। पूर्वमपि भाषाशिक्षणस्य सिद्धान्तानां सम्पर्के वीडियो उपलभ्यते, तदपि द्रष्टुं भवन्तः अर्हन्ति। अत्र प्रश्नं करोति कुशाग्र सामान्य मंदबुद्धि छात्राणां कृते कः सिद्धान्तः समुपयुक्तः इत्युक्ते बुद्धिमान्, सामान्यवर्गस्य छात्रः पुनश्च मंदबुद्धिव्यक्ति, एतेषां कृते कः सिद्धान्तः समुपयुक्तः? अत्र पश्यामः चेत् समुचित उत्तरं भवति छात्रः कीदृशः अपि भवतु, सर्वदा अथवा भिन्नभिन्नकक्षायां भिन्नभिन्नछात्राः भवन्तु, किन्तु सर्वदा अस्माकं व्यक्तिगतभिन्नतायाः सिद्धान्तः। अत्र कः सिद्धान्तः समुपयुक्तः? व्यक्तिगतसिद्धान्तः।
तत्र अनुपातक्रम इत्यादि विषये न द्रष्टव्यं, समवायोऽपि न कर्तव्यं, मौखिककार्यमपि न कर्तव्यम् इति भिन्नभिन्नक्षेत्रबालाः सन्ति तेषां कृते व्यक्तिगतध्यानमेव दातव्यम् अस्माकं। परवर्ती प्रश्नः अस्ति, चतुर्दशप्रश्नः भवति, संस्कृतभाषाशिक्षणे प्रथमं मौखिककार्यं ततः लिखितकार्यं च भवेत् इत्यत्र संस्कृतभाषाशिक्षणसिद्धान्तः कः? भाषाशिक्षणसिद्धान्तसम्पर्के प्रश्नः सम्प्रति आगच्छति एव। प्रारम्भिकसमये किं भवति, मौखिककार्यं प्रचलति, मौखिककार्यात् परमेव किं भवति, लिखितकार्यं भवति। अत्र संस्कृतभाषाशिक्षणसिद्धान्तसम्पर्के एतेषु कः सिद्धान्तः आगच्छति? प्रारम्भिकसमये मौखिकम्, अनन्तरं लिखितं। रुचे सिद्धांत, बहुमुखी सिद्धांत, अनुपातस्य क्रमस्य च सिद्धांत, सक्रियतायाः सिद्धांत। पश्यामः चेत् तत्र समुचित विकल्पः भवति अनुपात क्रमस्य च सिद्धांत। अस्माकं भाषाशिक्षणस्य सोपानानि सन्ति किल, तत्र प्रारम्भिकसमये भाषणम् आगच्छति, अनन्तरं लेखनम् आगच्छति। अतः एतत् किम् अस्ति, क्रमः अस्ति। मौखिककार्यात् परं लेखनकार्यं तस्य क्रमः अस्ति। अतः अत्र समुचितविकल्पः किं भवति, मौखिककार्यात् परं यत् लेखनकार्यं प्रचलति तत् किम् उच्यते, नाम अनुपातक्रमस्य च सिद्धान्तः इति। अतः सम्यक् विकल्पः अत्र भवति ऑप्शन सी, अनुपातक्रमस्य च सिद्धान्तः। यतोहि मौखिकात् परं लेखनम् आगच्छति, कदाचित् श्रवणात् परं भाषणम् आगच्छति चेत् तदपि अनुपात अथवा अनुपातक्रमस्य सिद्धान्ते भविष्यति। रुचिसिद्धान्त इत्युक्ते छात्राणां रुचिः कस्मिन् क्षेत्रे अस्ति तद्दृष्ट्वा यदि पाठनं प्रचलति तद् भवति रुचिसिद्धान्तः। परवर्ती प्रश्नं गच्छामः, पूर्वज्ञानात् परं नवीनज्ञानं प्रदेयम् इत्यत्र शिक्षणसिद्धान्तः किं सूत्रम्? पूर्वज्ञानात् परं नवीनज्ञानात् प्रदेयम्, एतादृशसिद्धान्तं किं भवति अथवा सिद्धान्तसूत्रं किं? सूक्ष्मात् स्थूलं प्रति, ज्ञातात् अज्ञातं प्रति, संश्लेषणात् विश्लेषणं प्रति, कठिनात् सरलं प्रति। पश्यामः चेत् तत्र समीचीनविकल्पः भवति ज्ञातात् अज्ञातं प्रति। पूर्वम् इत्युक्ते यद् भवन्तः जानन्ति, परम् इत्युक्ते नूतनं भवति। यथा पश्यन्तु, पञ्चतन्त्रविषये भवन्तः पाठयितुम् इच्छन्ति। इदानीं पञ्चतन्त्रविषये पाठनात् पूर्वं छात्राणां किमपि ज्ञानं नास्ति। पञ्चतन्त्रहितोपदेशविषये छात्राणां किमपि ज्ञानं नास्ति। इदानीं ते अज्ञानाः सन्ति, पञ्चतन्त्रहितोपदेशविषये तेषां ज्ञानं किमपि नास्ति, इदानीं ते अज्ञानी सन्ति। अतः पञ्चतन्त्रहितोपदेशपर्यन्तं नेतुं वयं किं कर्तुं शक्नुमः? छात्राणां कृते प्रश्नः भवितुम् अर्हन्ति, लघुबालाः किं द्रष्टुम् इच्छन्ति? तत्र छात्राः वदन्ति हा लघुबालाः कार्टून् इत्यादि द्रष्टुम् इच्छन्ति। अच्छा, कार्टून् मध्ये के सन्ति? न कार्टून् मध्ये एव पशुपक्षिणः अधिकाधिकाः सन्ति एव, उत्तममस्ति। अच्छा, पुरातनकाले यदा दूरदर्शनं न आसीत् तस्मिन् समये छात्राः किं दृष्ट्वा आनन्दं स्वीकुर्वन्ति स्म? तस्मिन् समये छात्राः उत्तरं न वक्तुम् अर्हन्ति पशुपक्षिणां। तस्मिन् समये पञ्चतन्त्रहितोपदेशवत् एव कथा आसन्, ताः कथा पठित्वा ते आनन्दं प्राप्नुवन्तः आसन्। अतः इदानीम् एवमपि वयं पञ्चतन्त्रहितोपदेशम् इदानीं पठामः। अतः यस्मिन् विषये छात्रस्य ज्ञानं न भवति तद्भवति अज्ञानम्, अज्ञातम्। अज्ञातं प्रति नयनात् पूर्वं किं भवेत्, ज्ञानं प्रारम्भिकः आवश्यकमेव। परवर्ती प्रश्नं प्रति गच्छामः, गुरुमुखम् इति साधनं भवति, शिक्षकस्य मुखं कस्य कौशलस्य साधनम् इति प्रश्नं करोति। भाषाकौशलस्य, श्रवणकौशलस्य, लेखनकौशलस्य, पठनकौशलस्य। गुरुमुखम् इति कस्य साधनं भवति? अत्र समीचीनं विकल्पः किं भवति इत्युक्ते श्रवणकौशलं। शिक्षकस्य मुखात् एव श्रुत्वा वयं किं कुर्मः, पठनं कुर्मः, शास्त्राध्ययनं कुर्मः, अथवा यथा माता पिता इत्यादि शब्दं वयं यदा अस्माकं कर्णे प्रारम्भिकसमये कर्णपातः अभवत् तस्मिन् समये एतत् सर्वं श्रवणकौशलम् आसीत्। ते अपि अस्माकं गुरवः आसन्। प्रारम्भिकसमये वयं श्रुत्वा एव एतत् सर्वं ज्ञातवन्तः। अतः सम्यक् विकल्पः अत्र श्रवणकौशलम् इति भवति। परवर्ती प्रश्नः अस्ति, संस्कृत अध्यापनस्य श्रव्यदृश्यसाधनं विद्यते। श्रव्यदृश्यसाधनम् एतेषु किम् अस्ति? पूर्वं चर्चां कृतवान्, पुनश्च न करोमि। दूरदर्शनम् इति सम्यक् विकल्पः भवति। प्रतिकृति इत्युक्ते एतत् भवति जेरोक्स्, यत् मोडेल् भवति किल, यथा महात्मागान्धी इति विषयः अस्ति। महात्मागान्धीं तु साक्षात् प्रदर्शयितुं न शक्नुमः, अतः तस्य फोटोकॉपी दर्शयामः। श्यामपट्ट तु अस्ति एव श्रव्योपकरणं, श्यामपट्टविषये न संशयः। ध्वनि अभिलेखः इत्युक्ते टेप् रेकार्ड् आदि इत्यादयः, अथवा अभिलेखः अपि यत् रेकार्ड् भूत्वा एव भवति। अतः सम्यक् उत्तरम् अत्र भवति दूरदर्शनम् एव श्रव्यदृश्य उपकरणं। परवर्ती प्रश्नं पश्यामः, संस्कृतभाषाशिक्षणसमये नगरस्य भौगोलिकस्थितिम् अवगन्तुं कस्य अधिगमसाधनस्य प्रयोगं कर्तुं शक्यते? मानचित्रस्य, रेखाचित्रस्य, पत्राकस्य, श्यामपट्टस्य। पश्यामः चेत् तत्र समीचीनविकल्पः भवति। संस्कृतभाषाशिक्षणसमये नगरस्य भौगोलिकस्थितिम् अवगन्तुं वयं कस्य प्रयोगम् इत्युक्ते
भूगोलविषयः अस्ति, अतः मानचित्रमेव अस्ति। मानचित्रस्य वयं प्रयोगं कर्तुं शक्नुमः एव। श्यामपट्टद्वारा तु नाम नगरस्य स्थितिं दर्शयितुं न शक्नुमः, पत्रद्वारा अपि न दर्शयितुं शक्नुमः, रेखाचित्रद्वारा अपि दर्शयितुं न शक्नुमः। अतः सम्यक् विकल्पः मानचित्रम् इति भवति। देशस्य अपि स्थितिः इत्यादि विषये दर्शयितुं मानचित्राणामेव आवश्यकं भवत्येव। परवर्ती प्रश्नं प्रति गच्छामः। पाठ्यपुस्तकस्य स्थानं शिक्षणे महत्त्वपूर्णं विद्यते, किमर्थम् इति प्रश्नं करोति एव। पाठ्यपुस्तकानाम् आवश्यकता शिक्षणे महत्त्वपूर्णं किमर्थं भवति? बालकानां ज्ञानस्य सीमा विस्ताराय अथवा व्यावहारिकज्ञानसम्पादनाय एतत् अभवत् पूर्वमेव। छात्रेषु स्वाध्यायप्रति रुच्युत्पादनाय अथवा उपयुक्तानां सर्वेषाम् उद्देश्यानां सम्पादनाय। पश्यामः चेत् अत्र सम्यक् विकल्प ऑप्शन डी भवति। ज्ञानस्य सीमा विस्तारनिमित्तम् आवश्यकं भवति पाठ्यपुस्तकं, व्यावहारिकज्ञानप्राप्तिनिमित्तमपि आवश्यकं भवति, छात्र स्वयं स्वाध्यायनिमित्तमपि पाठ्यपुस्तकम् आवश्यकं भवति। यदि पाठ्यपुस्तकं न भवति छात्र स्वयं स्वाध्यायं कर्तुमपि न शक्नोति। अतः सम्यक् विकल्पः अत्र किं भवति? उपयुक्तः सर्वे इति। अन्तिमप्रश्नः अस्ति, पश्यन्तु। शिक्षणविधीनां समीकरणे शिक्षास्तरस्य उन्नतीकरणे च सहायकः भवति। शिक्षणविधीनां समीकरणं कर्तुं पुनः अथवा शिक्षास्तरम् उन्नतीकर्तुं कः सहायकः भवति? पाठ्यपुस्तकं, मूल्याङ्कनं, गृहकार्यम् अथवा अध्यापनं। वयं यासां विधीनां प्रयोगं कुर्मः ताः विधयः सम्यक् अस्ति अथवा अस्माकं शिक्षादानं सम्यक् अस्ति न, एतत् सर्वं ज्ञातुं वयं किं कर्तुं शक्नुमः, अथवा शिक्षणस्तरं किञ्चित् उन्नति अग्रे नेतुं वयं किं कर्तुं शक्नुमः? अत्र सम्यक् विकल्पः किं भवति इत्युक्ते मूल्याङ्कनम् इति। मूल्याङ्कनद्वारा वयं सर्वं किं कर्तुं शक्नुमः? परिशीलनं कर्तुं शक्नुमः। पाठ्यपुस्तकं तु एकः तस्य अंशः भवति। गृहकार्यद्वारा छात्रः शिक्षणे नाम संलग्नः भवति। सम्यक् विकल्पः अत्र मूल्याङ्कनम् इति भवति। द्वितीयविकल्पः एव सम्यक् अस्ति अत्र। मित्राणि, एतत् अद्यतनसत्रम् आसीत् यत्र वयं अत्यावश्यक एव प्रश्नान् अत्र आलोचितवन्तः। पुनः मिलामः आगामि सत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः, शुभरात्रि।